मुक्ता पद्धतिः अष्टादशी बद्धानां यत्र नित्यानां मुक्तानाम् ईश्वरस्य च प्रत्यक्षं शेषशेषित्वं सा मे सिद्ध्यतु पादुका। बद्धानां यत्र नित्यानां मुक्तानाम् ईश्वरस्य च प्रत्यक्षं शेषशेषित्वं सा मे सिद्ध्यतु पादुका। तव रङ्गधुरीण पादरक्षे विमला मौक्तिकपद्धतिर्विभाति सुहृदि त्वयि साधितापवर्गैः समये सङ्क्रमितेव साधुकृत्या शरणागतसस्यमालिनीयं तव मुक्तामणिरश्मिनिर्जरौघैः ननु रङ्गधुरीण पादरक्षे जगति नित्यमदैव मातृकाभूत्। अधिविष्णुपदं परिस्फुरन्ती नवमुक्तामणिनिर्मलप्रकाशा परिपुष्यसि मङ्गलानि पुंसां प्रतिपच्चन्द्रकलेव पादुके त्वम्। निहिता नवमौक्तिकावलिस्त्वाम् अभितः काञ्चनपादुके मुरारेः नखचन्द्रमसां पदाश्रितानां प्रतिमा चन्द्रपरम्परेव भाति समतामुपैति वपुषापि सदा भवदीयमौक्तिकमहच्चुरिता हरिपादुके हरिपदोद्भवया कनकापगा सुरपुरापगया तव रङ्गचन्द्रतपनीयपादुके विमला समुद्वहति मौक्तिकावलिः चरणारविन्दनखचन्द्रमण्डल प्रणयोपयातनवतारकारुचिम् चन्द्रचूडमकुटेन लालिता चारुमौक्तिकमयूखपाण्डरा रङ्गनाथपदपद्मसङ्गिनी लक्ष्यसे सुरधुनीव पादुके ये भजन्ति भवतीं तवैव ते मौक्तिकद्युतिविकल्पगङ्गया वर्धयन्ति मधुवैरिपादुके मौलिचन्द्रशकलस्य चन्द्रिका मुक्तामयूकैर्नियतं त्वदीयैः आपूरयिष्यन्नवतं सचन्द्रम् बिभर्तिरङ्गेश्वरपादरक्षे देवो महान् दर्शितसन्नतिस्त्वां परिष्कृता मौक्तिकरश्मिजालैः पदस्य गोप्त्री भवती मुरारेः भवत्यनेकोर्मिसमाकुलानां पुंसां तमः सागरपोतपात्री रङ्गेशपादप्रतिपन्नभोगां रत्नानुविद्धैर्महितां शिरोभिः मुक्तावदातां मणिपादुके त्वां मूर्तिं भुजङ्गाधिपतेः प्रतीमः मुकुन्दपादावनिमौक्तिकैस्ते ज्योत्स्नामयं विश्वमिदं दिवापि वैमानिकानां न भजन्ति येन व्याकोचतामञ्जलिपद्मकोशाः समाश्रितानामनघां विशुद्धिं त्रासव्यपायं च वितन्वती त्वं सायुज्यमापादयसि स्वकीयैः मुक्ताफलैर्माधवपादुके नः अवैमि पादावनिमौक्तिकानां कीर्णामुदग्रैः किरणप्ररोहैः यात्रोत्सवार्थं विहितां मुरारेः अभङ्गुरामङ्कुरपालिकां त्वाम् शिवत्वहेतुं सकलस्य जन्तोः स्रोतो विशेषैः सुभगामसङ्ख्यैः मुक्तामयूखैः सुरसिन्धुमन्यां पुष्णासि रङ्गेश्वरपादुके त्वं रङ्गेशयानस्य पदावनि त्वां लावण्यसिन्धोः सविधे निषण्णा परिस्फुरन्मौक्तिकजालदृश्यां प्रसूतिभिन्नां प्रतियन्ति शुक्तिम् अवैमि रङ्गेश्वरपादरक्षे मुक्ताफलानि त्वयि निस्तुलानि तेनैव कल्पान्तरतारकाणां मुक्तानि बीजानि जगद्विधात्रा विक्रम्यमाणमभवत् क्षणमन्तरिक्षं माया विना भगवता मणिपादरक्षे
व्योमापगा विपुलबुद्बुददर्शनीयैः मुक्ताफलैस्तव शुभैः पुनरुक्ततारम् लक्ष्मीविहाररसिकेन पदावनि त्वं रक्षाविदौ भगवता जगतो नियुक्ता सत्त्वं तदर्हमिव दर्शयसि प्रभूतं मुक्तामयूखनिकरेण विसृत्वरेण पादार्पणेन भवतीं प्रतिपद्यमाने श्रीरङ्गचन्द्रमसि संवृतमौक्तिकश्रीः अङ्गीकरोषि चरणावनिकान्तिमग्र्याम् उद्भिद्यमानकुमुदेव कुमुद्वती त्वं त्रय्यन्तहर्म्यतळवर्णसुधायितेन ज्योत्स्नाविकल्पितरुजामणिपादुके त्वं मुक्तामयीमुरभिदङ्घ्रिसरोजभाजां वर्णेन ते शमयसीव सतामवर्णं वैकुण्ठपादनखवासन एव नित्यं पादावनि प्रसुवते तव मौक्तिकानि अच्छिन्नतापशमनाय समाश्रितानाम् आलोकमण्डलमिषादमृतप्रवाहम् रामानुवृत्तिजटिले भरतस्य मौलौ रङ्गाधिराजपदपङ्कजरक्षिणि त्वम् एकातपत्रितजगत्रितया द्वितीयं मुक्तांशुभिः कृतवती नवमातपत्रम् पादावनिस्फुटमयूखमधुप्रवाहा मुग्धा परिस्फुरति मौक्तिकपद्धतिस्ते रूढस्य रङ्गपतिपादसरोजमध्ये रेखात्मनः सुरतरोरिव पुष्पपङ्क्तिः आम्रेडितैः पदनखेन्दुरुचामनोज्ञैः मुक्तांशुभिर्मुरभिदो मणिपादुके त्वं स्वाभाविकीं सकलजन्तुषु सार्वभौमीं प्रायः प्रसत्तिममलां प्रकटीकरोषि निस्सीमपङ्कमलिनं हृदयं मदीयं नाथस्य रङ्गवसतेरधिरोढुमिच्छोः मातस्तवैव सहसा मणिपादरक्षे मुक्तांशवस्फटिकसौधतुलां नयन्ती श्यामा तनुर्भगवतः प्रतिपन्नतारा त्वं चन्द्रिका विमलमौक्तिकदर्शनीया स्थाने तदेतदुभयं मणिपादरक्षे बोधं क्षणान्नयति बुद्धिकुमुद्वतीं नः उद्गाढपङ्कशमनैर्मणिपादरक्षे मुक्तांशुभिर्मुरभिदो नखरश्मिभिन्नैः चूडापदेषु निहिता त्रिदशेश्वराणां तीर्थोदकैस्नपयसीव पदार्थिनस्तान् रङ्गेशपादनखचन्द्रसुधानुलेपं सम्प्राप्य सिद्धगुलिका इव तावकीनाः संसारसंज्वरजुषां मणिपादरक्षे सञ्जीवनाय जगतां प्रभवन्ति मुक्ताः भावोत्तरैरधिगता भरतप्रधानैः प्रत्युक्तमौक्तिकमिषेण विकीर्णपुष्पा रङ्गेश्वरस्य नियतं त्वयि लास्य भाजः रङ्गस्थलीव ललिता मणिपादुके त्वं मन्ये मुकुन्दचरणावनिमौलिदेशे विन्यस्य देवि भवतीं विनतस्य शम्भोः आपादयन्त्यधिकृताः प्रतिपन्नतारं चूडातुषारकिरणं तव मौक्तिकौघैः पद्मापतेर्विहरतः प्रियमाचरन्ती मुक्तामयूकनिवहैः पुरतो विकीर्णैः कन्दानि काञ्चनपदावनि पद्मिनीनां मन्ये विनिक्षिपसि मन्दिरदीर्घिकासु आशास्य नूनमनघां मणिपादरक्षे चन्द्रस्य वारिधिसुता सहजस्य वृद्धिं धात्रीं मुकुन्दपदयोरनपायिनीं त्वां ज्योत्स्ना समाश्रयति मौक्तिकपङ्क्तिलक्ष्यात् ये नामकेऽपि भवतीं विनयावनम्रैः उत्तंसयन्ति कृतिनः क्षणमुत्तमाङ्गैः इच्छन्ति रङ्गनृपतेर्मणिपादरक्षे त्वन्मौक्तिकौघनियतामिह ते विशुद्धिम् अनुदिनललितानाम् अङ्गुलीपल्लवानां जनितमुकुलशोभैर्देवि मुक्ताफलैस्त्वं प्रकटयसि जनानां पादुके रङ्गभर्तुः पदसरसिजरेखा पाञ्चजन्यप्रसूतिं
बलिविमथनवेला व्यापिनस्तस्य विष्णोः पदसरसिजमाध्वी पावनी देवि नूनं जननसमयलग्नां जाह्नवी तावकानां वहति चरणरक्षे वासनां मौक्तिकानां मधुरिपपदमित्रैर्वैरमिन्दोः सरोजैः शमयितुमिव ताराः सेवमानाश्चिरं त्वां प्रचुरकिरणपूराः पादुके संश्रितानां कलिकलुषमशेषं क्षालयन्तीव मुक्ताः मुकुलितपरितापां प्राणिनां मौक्तिकैः स्वैः अमृतमिव दुहानां माद्रिये पादुके त्वां विषधरपणपङ्क्तिर्यत्प्रभावेन मन्ये ललितनटनयोग्यं रङ्गमासीन्मुरारेः सकृदपि विनतानां त्रासमुन्मूलयन्तीं त्रिभुवनमहनीयां त्वामुपाश्रित्य नूनं न जहति निजकान्तिं पादुके रङ्गभर्तुः चरणनखमणीनां सन्निधौ मौक्तिकानि भुवनमिदमशेषं बिभ्रतो रङ्गभर्तुः पदकमलमिदं ते पादुके धारयन्त्याः चिरविहरणखेदात् संवृतानां भजन्ति श्रमजलकणिकानां सम्पदं मौक्तिकानि प्रकटितयशसां ते पादुके रङ्गभर्तुः द्विगुणितनखचन्द्रज्योतिषां मौक्तिकानां करणविलयवेला कातरस्यास्य जन्तोः शमयति परितापं शाश्वती चन्द्रिकेयं दिव्यं धाम स्थिरमभियतां देवी मुक्तामणीनां मध्ये कश्चिद्भवति मधुजित् पादुके तावकानां न्यस्तो नित्यं निजगुणगणव्यक्तिहेतोर्भवत्या आत्मज्योतिःशमिततमसां योगिनामन्तरात्मा शुद्धे नित्यं स्थिरपरिणतां देवि विष्णोः पदे त्वाम् आस्थानीं ताममितविभवां पादुके तर्कयामि आलोकैस्वैर्भुवनमखिलं दीपवत् व्याप्य कामं मुक्ताः शुद्धिं यदुपसदनाद् बिभ्रतिस्त्रासहीनाः प्राप्ता शौरेश्चरणकमलं पादुके भक्तिभाजां प्रत्यादेष्टुं किमपि वृजिनं प्रापिता मौलिभागं देवेन त्वं दशशतदृशा दन्तिराजस्य धत्से मूर्ध्न्यस्ता मुखपटरुचिं मौक्तिकानां प्रभाभिः तव हरिपादुके पृथुलमौक्तिकरत्नभुवः प्रचलदमर्त्यसिन्धुलहरी सह धर्मचराः पदमजरामरं विदधते कथमम्बसतां प्रणतसुरेन्द्रमौलिपलितं करणाः किरणाः कपर्दे कस्यापि क्षितिधरपदत्रायिणि तथा मुहुर्गङ्गामन्यां क्षरति तव मुक्तामणिमहः मुदारम्भः कुम्भस्थलमनुकलं सिञ्चति यथा निरालम्बोलम्बोदरकळभशुण्डालचुळकः मुकुन्दपदरक्षिणि प्रगुणदीप्तयस्तावकाः शरन्त्यमृतनिर्झरं कमपि मौक्तिकग्रन्थयः मनागपि मनीषिणो यदनुषङ्गिणस्तत्क्षणात् जरामरणदन्तुरं जहति हन्त तापत्रयम् देवश्रीपदलाक्षया तिलकितस्तिष्ठत्युपर्येव ते गौरीपादसरोजयावकधनीमूले समालक्ष्यते इत्थं जल्पति दुर्मदान्मुरभिदः शुद्धान्तचेटीजने प्रायस्त्वं मणिपादुके प्रहसिता मुक्ता मयूखच्छलात् रङ्गेशचरणरक्षा सा मे विदधातु शाश्वतीं शुद्धिं यन्मौक्तिकप्रभाभिः श्वेतद्वीपमिव सह्यजाद्वीपं रङ्गेशचरणरक्षा सा मे विदधातु शाश्वतीं शुद्धिं यन्मौक्तिकप्रभाभिः श्वेतद्वीपमिव सह्यजाद्वीपम् इति श्रीपादुकासहस्रे मुक्तापद्धतिः 18